नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। UAE राष्ट्रे गोल्डन विसा सम्पादने नूतन निबन्धनाः सर्वकारेण आविष्कृताः सन्ति। UAE राष्ट्रे नूतन भवनम् उत रियल एस्टेट संघयुक्तस्य च गोल्डन विसा सम्पादयितुं शक्यते। यदि पूर्वविसा सम्बन्धी दण्डः शिष्टद्रव्यं वा अस्ति तर्हि गोल्डन विसा सम्पादने ते अर्हाः न भवन्ति। अनयोः प्रत्यर्पणात् परमेव गोल्डन विसा सम्पादयितुं शक्यते। अपेक्षकस्य अवरदः 20 लक्षं दिर्हस्य आस्तिः भवेत्। 18 वयस्कानाम् उपरि स्थितानाम् अपेक्षकानां वैद्यपरिशोधना द्विवर्ष भीमपरिरक्षा च निर्बन्धा एव। बेङ्गलूरु नगरे नम्म यलोरथ्यायां प्रथमतः 7 निस्थानानि प्रवर्तनक्षमानि अभूवन्। 19 दैर्घ्ययुक्ता यलोरथ्या RV मार्गादारभ्य उद्योगमेखलासु सम्बन्ध्य बोम्मसान्द्रं यावत् गच्छति। बेङ्गलूरु नगरस्य सार्वजनीनपरिवहनसंविधानस्य ऊर्जं भवति यलोरथ्या। परिवहनसम्मर्दात् दूयमानस्य बेङ्गलूरु नगरस्य अत्यावश्यकजनकं भवति मेट्रो रथ्या। अस्यां रथ्यायाम् आहत्य 16 रेल् निस्थानानि सन्ति। प्रथमतया 7 निस्थानानि ततः परं 9 निस्थानानि च भवेयुः। प्रभाते 5 वादनादारभ्य रात्रौ 11 वादनपर्यन्तम् अनुस्यूततया मेट्रोयानसेवनं भविष्यति। आदौ 3 ट्रेन् यानानि चलन्ति। प्रथमनिस्थानादारभ्य अन्तिमनिस्थानं यावत् आगन्तुम् 80 निमेषाः पर्याप्ताः भवन्ति। धन्यवादः।